विनायक अष्टोत्तरशतनामि स्तोत्रम्। श्रीगणेशाय नमः। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः। स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निगर्वच्छिदिन्द्र श्रीप्रदो वाणीप्रदायकः। सर्वसिद्धिप्रदः सर्वतनया सर्वरिप्रियः। सर्वात्मकः सृष्टिकर्ता देवानीकार्चितः शिवः। सिद्धिबुद्धिप्रदः शान्तो ब्रह्मचारी गजाननः। द्वयमातरो मुनिस्तुत्यो भक्तविघ्नविनाशनः। एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः। लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः। काव्योग्रहपति कामी सोमसूर्याग्निलोचनः। पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः। अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः। बीजापूरफलासक्तो वरदः शाश्वतकृती। द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत्। श्रीदोज उत्पलकरः श्रीपति स्तुतिहर्षितः। कुलाद्रिभेता जटिलश्चन्द्रचूडो मरेश्वरः। नागयज्ञोपवीति च कल्लिकल्मषनाशनः। स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः परः। स्थूलतुण्डो ग्रणीधीरो वागीशः सिद्धिदायकः। दुर्वा बिल्वप्रिया कान्ता पापहारी समाहितः। आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः। शान्तोचितार्चः कैवल्यो सच्चिदानन्दविग्रहः। ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः। प्रमत्तदैत्यभयदो व्यक्तमूर्तिर्मूर्तिमान्। शैलेन्द्रतनयोत्सङ्ग खेलनोत्सुकमानसः। स्वालावर्णसुधारासार जितमन्मथ विग्रह। समस्तजगदाधारो मायी मूषकवाहन। रमार्चितो विधिश्चैव श्रीकण्ठो विबुधेश्वरः। चिन्तामणिद्वीपपतिः परमात्मा गजाननः। हृष्टतुष्टा प्रसन्नात्मा सर्वसिद्धिप्रदायकः। अष्टोत्तरशतैर्नैवं नाम्ना विघ्नेश्वरं विभुं। यः पूजयेत् तेनैव भक्त्या सिद्धिविनायकं। दुर्वादले बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः। सर्वकामानमाप्नोति सर्वविघ्नैः प्रमुच्यते। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः। स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निगर्वच्छिदिन्द्र श्रीप्रदो वाणीप्रदायकः। सर्वसिद्धिप्रदः सर्वतनया सर्वरिप्रियः। सर्वात्मकः सृष्टिकर्ता देवानीकार्चितः शिवः। सिद्धिबुद्धिप्रदः शान्तो ब्रह्मचारी गजाननः। द्वयमातरो मुनिस्तुत्यो भक्तविघ्नविनाशनः। एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः। लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः। काव्योग्रहपति कामी सोमसूर्याग्निलोचनः। पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः। अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः। बीजापूरफलासक्तो वरदः शाश्वतकृती। द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत्। श्रीदोज उत्पलकरः श्रीपति स्तुतिहर्षितः। कुलाद्रिभेता जटिलश्चन्द्रचूडो मरेश्वरः। नागयज्ञोपवीति च कल्लिकल्मषनाशनः। स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः परः। स्थूलतुण्डो ग्रणीधीरो वागीशः सिद्धिदायकः। दुर्वा बिल्वप्रिया कान्ता पापहारी समाहितः। आश्रितश्रीकरः सौम्यो
भक्तवाञ्छितदायकः शान्तोच्युतार्च्यः कैवल्यो सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदो व्यक्तमूर्तिर्मूर्तिमान् शैलेन्द्रतनयोत्सङ्ग खेलनोत्सुकमानसः स्वालावर्णसुधारासार जितमन्मथ विग्रह समस्तजगदाधारो मायी मूषकवाहन रमार्चितो विधिश्चैव श्रीकण्ठो विबुधेश्वरः चिन्तामणिद्वीपपतिः परमात्मा गजाननः हृष्टतुष्टा प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैर्नैवं नाम्ना विघ्नेश्वरं विभुं यः पूजयेत् तेनैव भक्त्या सिद्धिविनायकं दुर्वादलै बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वकामानमाप्नोति सर्वविघ्नैः प्रमुच्यते। नायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदिन्द्र श्रीप्रदो वाणीप्रदायकः सर्वसिद्धिप्रदः सर्वतनया सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवानीकार्चितः शिवः सिद्धिबुद्धिप्रदः शान्तो ब्रह्मचारी गजाननः द्वयमातुरो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः काव्योग्रहपति कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजापूरफलासक्तो वरदः शाश्वतकृति द्विजप्रियो वीतभयो गदीचक्रीक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाद्रिभेता जटिलश्चन्द्रचूडोमरेश्वरः नागयज्ञोपवीति च कल्लिकल्मषनाशनः स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः परः स्थूलतुण्डो गणिधीरो वागीशः सिद्धिदायकः दुर्वा बिल्वप्रिया कान्ता पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तोच्युतार्च्यः कैवल्यो सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदो व्यक्तमूर्तिर्मूर्तिमान् शैलेन्द्रतनयोत्सङ्ग खेलनोत्सुकमानसः स्वालावर्णसुधारासार जितमन्मथ विग्रह समस्तजगदाधारो मायी मूषकवाहन रमार्चितो विधिश्चैव श्रीकण्ठो विबुधेश्वरः चिन्तामणिद्वीपपतिः परमात्मा गजाननः हृष्टतुष्टा प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैर्नैवं नाम्ना विघ्नेश्वरं विभुं यः पूजयेत् तेनैव भक्त्या सिद्धिविनायकं दुर्वादलै बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वकामानमाप्नोति सर्वविघ्नैः प्रमुच्यते। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदिन्द्र श्रीप्रदो वाणीप्रदायकः सर्वसिद्धिप्रदः सर्वतनया सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवानीकार्चितः शिवः सिद्धिबुद्धिप्रदः शान्तो ब्रह्मचारी गजाननः द्वयमातुरो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो
हरिर्ब्रह्मविदुत्तमः काव्योग्रहपति कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजापूरफलासक्तो वरदः शाश्वतकृति द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपति स्तुतिहर्षितः कुलाद्रिभेता जटिलश्चन्द्रचूडो मरेश्वरः नागयज्ञोपवीति च कल्लिकल्मषनाशनः स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः परः स्थूलतुण्डो गणिधीरो वागीशा सिद्धिदायकः दुर्वा बिल्वप्रिया कान्ता पापहारी समाहितः आश्रित श्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तोच्युतार्च्यः कैवल्यो सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदो व्यक्तमूर्तिर्मूर्तिमान् शैलेन्द्रतनयोत्सङ्ग खेलनोत्सुकमानसः स्वालावर्णसुधारासार जितमन्मथ विग्रह समस्तजगदाधारो मायी मूषकवाहन रमार्चितो विधिश्चैव श्रीकण्ठो विबुधेश्वरः चिन्तामणिद्वीपपतिः परमात्मा गजाननः हृष्टतुष्टा प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैर्नैवं नाम्ना विघ्नेश्वरं विभुं यः पूजयेत् तेनैव भक्त्या सिद्धिविनायकं दुर्वादलै बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वकामानमाप्नोति सर्वविघ्नैः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदिन्द्र श्रीप्रदो वाणीप्रदायकः सर्वसिद्धिप्रदः सर्वतनया सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवानीकार्चितः शिवः सिद्धिबुद्धिप्रदः शान्तो ब्रह्मचारी गजाननः द्वयमातरो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः काव्योग्रहपति कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरः चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजापूरफलासक्तो वरदः शाश्वतकृति द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपति स्तुतिहर्षितः कुलाद्रिभेता जटिलश्चन्द्रचूडो मरेश्वरः नागयज्ञोपवीति च कल्लिकल्मषनाशनः स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः परः स्थूलतुण्डो गणिधीरो वागीशा सिद्धिदायकः दुर्वा बिल्वप्रिया कान्ता पापहारी समाहितः आश्रित श्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तोच्युतार्च्यः कैवल्यो सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदो व्यक्तमूर्तिर्मूर्तिमान् शैलेन्द्रतनयोत्सङ्ग खेलनोत्सुकमानसः स्वालावर्णसुधारासार जितमन्मथ विग्रह समस्तजगदाधारो मायी मूषकवाहन रमार्चितो विधिश्चैव श्रीकण्ठो विबुधेश्वरः चिन्तामणिद्वीपपतिः परमात्मा गजाननः हृष्टतुष्टा प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतैर्नैवं
नाम्ना विघ्नेश्वरं विभुं यः पूजयेत् नेनैव भक्त्या सिद्धिविनायकं दुर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वकामानमाप्नोति सर्वविघ्नैः प्रमुच्यते।